महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं वेषनं भद्रं मृत्युं नमाम्यहं सुन्दराय शुभांगाय मङ्गलाय मगोदते सिंहशैलनिवासाय श्रीनृसिंहाय मङ्गलम् सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नचक्र प्रचोदयात् श्रियकान्ताय कल्याण गुणजये निधयेर्तिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनपरैर्मथाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् निरञ्जनाय विद्महे निराभासाय धीमहि तन्नः श्रीनिवास प्रचोदयात् त्रैलोक्यमोहनाय विद्महे आत्मकृष्णाय धीमहि तन्नो गुरुवादपुरीश प्रचोदयात् ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् ॐ ज्ञानगम्याय विद्महे नारायण सगोदर्यै धीमहि तन्नो श्रीकृष्णमारी प्रचोदयात् या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रीविद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः पराशक्त्यै च विद्महे जगज्जनन्यै च धीमहि तन्नः शक्ति प्रचोदयात् गणाम्बिकायै विद्महे मगातपायै धीमहि तन्नो गौरी प्रचोदयात् महादेव्यै च विद्महे सुन्दरप्रियायै धीमहि तन्नो मीनाक्षी प्रचोदयात् चित्सभेशाग्ने सभानाथाय धीमहि तन्नो नटेश प्रचोदयात् भूतनाथाय विद्महे बहुपुत्राय धीमहि तन्नो शास्ता प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् ओम मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि असाध्यसाधकस्वामिन् असाध्यन्तव किं वद रामदूतकृपासिन्धो भक्तकार्यं साधय प्रभो गोष्पतीकृतवाराशं वशकीकृतराक्षसं रामायण महामाल रत्नं वन्दे अनिलात्मजम् आञ्जनेयाय विद्महे अतिवीराय धीमहि तन्नो हनुमत् प्रचोदयात् ॐ सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति वज्रनखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंह प्रचोदयात् प्रह्लाद वरद गोविंद सर्वदेश दशाकाले च व्याहत पराक्रम रामानुजार दिव्याज्ञां वर्धतामपि वर्धता।